नमः सर्वेभ्यः। संस्कृतव्याकरणे आहत्य 22 उपसर्गाः सन्ति। प्र, परा, अप, सम, अनु, अव, निस्, निर्, दुस्, दुर्, वि, आङ्, नि, अधि, अपि, अति, सु, उत्, अभि, प्रति, परि तथा च उप। इयम् आवलिः वस्तुतः प्रादयः इति नाम्ना ज्ञायते, परन्तु एते सर्वे एव प्रादयः धातोः योगे प्रयुज्यन्ते चेत् एतेषाम् उपसर्गः इति अपि संज्ञा भवति। एतेषाम् उपसर्गाणां मुख्यं प्रयोजनं किम् इति चेत् एतैः धातूनाम् अर्थे परिवर्तनं क्रियते इति तु सर्वैः ज्ञायते। अस्मिन् विषये एका कारिका अपि सुप्रसिद्धा अस्ति। उपसर्गेण धात्वर्थो बलादन्यत्र नीयते, प्रहाराहार संहार विहार परिहारवत्। रु इति धातोः प्रयोगः प्र, आ, सम, वि तथा परि एतैः पञ्चभिः उपसर्गैः सह क्रियते चेत् पञ्च भिन्नाः अर्थाः सिद्ध्यन्ति इति अस्याः कारिकायाः आशयः। अनेन प्रकारेण धातोः अर्थे उपसर्गैः परिवर्तनं जायते इति स्पष्टम्। परन्तु अर्थं विहाय अन्यानि बहूनि अपि परिवर्तनानि कारयितुम् एते एव उपसर्गाः समर्थाः सन्ति इति एतेषाम् अपरः विशेषः। कीदृशानि एतानि परिवर्तनानि तदेव अद्य अष्टानां बिन्दूनाम् आधारेण विस्तरेण पठामः। प्रथमः, उपसर्गस्य योजनेन धातोः पदे परिवर्तनं संभवति। इत्युक्ते मूलरूपेण परस्मैपदी धातुः उपसर्गस्य उपस्थितौ आत्मनेपदी भवितुम् अर्हति। यथा जी जयति इति धातुः परस्मैपदी अस्ति, परन्तु वि तथा च परा इत्येताभ्यां कस्यापि उपसर्गस्य उपस्थितौ अस्य धातोः केवलम् आत्मनेपदस्यैव रूपाणि भवन्ति, यथा विजयते नो चेत् पराजयते। एवमेव कुत्रचित् मूलः आत्मनेपदी धातुः उपसर्गस्य उपस्थितौ परस्मैपदसंज्ञकः भवति। यथा रम रमते इति आत्मनेपदी धातुः, परन्तु वि नो चेत् आ नो चेत् परि इति उपसर्गस्य उपस्थितौ अस्मात् धातोः परस्मैपदस्यैव प्रत्ययाः भवन्ति, यथा विरमति आरमति परिरमति इत्यादिकम्। तृतीयमपि एकम् उदाहरणं ददामि। उपसर्गं विना प्रयुक्तः ज्ञा इति धातुः उभयपदी अस्ति। इत्युक्ते अस्य धातोः जानाति तथा जानीते इति द्वे अपि रूपे भवतः, परन्तु उपसर्गस्य उपस्थितौ अस्मात् धातोः केवलं परस्मैपदस्य एव प्रत्ययाः भवन्ति, यथा प्रजानाति उपजानाति इति। किञ्च तत्रापि अप सम नो चेत् प्रति एतेषु कश्चन उपसर्गः विशिष्टे अर्थे यदि प्रयुज्यते तर्हि परस्मैपदम् अपि बाधित्वा केवलम् आत्मनेपदस्यैव प्रत्ययाः भवन्ति, यथा शतं संजानीते शतं प्रतिजानीते इत्यादिकम्। अनेन प्रकारेण उपसर्गस्य उपस्थितौ धातोः पदे परिवर्तनं संभवति इति प्रथमः बिन्दुः। द्वितीयः, उपसर्गस्य योजनेन धातोः कर्मकत्वे अपि परिवर्तनं संभवति। इत्युक्ते सकर्मकः धातुः उपसर्गस्य उपस्थितौ अकर्मकः भवितुम् अर्हति, अकर्मकः धातुः च सकर्मकः भवितुम् अर्हति। प्रथमप्रकारस्य उदाहरणं गम इति धातुः सकर्मकः अस्ति, यथा रामः वनं गच्छति, परन्तु सम उपसर्गस्य उपस्थितौ अस्य धातोः अर्थे परिवर्तनं जायते, येन अस्य अकर्मकरूपेण प्रयोगः भवति। नद्यः सङ्गच्छन्ते इत्युक्ते नद्यः एकत्र मिलन्ति। अत्र कर्मपदस्य सम्भवः एव न वर्तते,
अतः अयम् अकर्मकः धातुः। एवमेव मूलरूपेण अकर्मकः धातुः उपसर्गस्य उपस्थितौ सकर्मकः अपि भवितुम् अर्हति, यथा स्था तिष्ठति इति मूलरूपेण अकर्मकः धातुः अधि इति उपसर्गस्य योगे विष्णुः वैकुण्ठम् अधितिष्ठति इति सकर्मकरूपेण प्रयुज्यते। एतादृशम् उपसर्गेण धातोः कर्मकत्वे अपि परिवर्तनं सम्भवति। इदानीम् उपसर्गैः कर्मपरिवर्तनं सम्भवति इति दृष्टं, पदपरिवर्तनं सम्भवति इति अपि दृष्टम्। तर्हि किम् उपसर्गेण गणपरिवर्तनं सम्भवति वा इति प्रश्नः जायते। अस्य प्रश्नस्य उत्तरमस्ति, उपसर्गेण तादृशं साक्षात् गणपरिवर्तनं नैव क्रियते, परन्तु कुत्रचित् उपसर्गस्य उपस्थितौ धातोः विकरणप्रत्ययस्य नियमनं सम्भवति। अस्य वस्तुतः एकम् एव उदाहरणं वर्तते। यस् प्रयत्ने इति दिवादिगणस्य धातुः अस्ति। अस्य धातोः लट् लकारस्य रूपे य इति विकरणप्रत्ययं योजयित्वा यस्यति इति रूपं सिद्ध्यति। परन्तु अस्य धातोः विषये दिवादिगणस्य विकरणप्रत्ययस्य स्थाने विकल्पेन भ्वादिगणस्य विकरणप्रत्ययः अ इत्यपि विधीयते, येन यस्सति इति रूपं सिद्ध्यति। अनेन प्रकारेण अस्य धातोः रूपद्वयं सम्भवति इति विशेषः। परन्तु यदि सम इति उपसर्गं विहाय अन्यः कोऽपि उपसर्गः यस् इति धातुना सह प्रयुज्यते, तर्हि अस्मात् धातोः केवलं दिवादिगणस्य य इत्येव विकरणप्रत्ययः सम्भवति। तत्र भ्वादिगणस्य अ इति विकरणप्रत्ययः नैव सम्भवति। इत्युक्ते प्रयस्यति, आयस्यति इत्यादीनि एव रूपाणि सम्भवन्ति। अनेन प्रकारेण उपसर्गस्य उपस्थितौ यस् इति धातोः विषये विकरणप्रत्ययस्य नियमनं कृतं दृश्यते। परन्तु इदम् एकमेव एतादृशम् उदाहरणम् अस्ति। अन्येषां धातूनां विषये उपसर्गेण विकरणप्रत्यये न हि किञ्चन परिवर्तनं दृश्यते। अग्रे गच्छामः। तृतीयः बिन्दुः, उपसर्गस्य उपस्थितौ केचन विशिष्टाः कृत् प्रत्ययाः धातुना सह योजयितुं शक्यन्ते। यथा केभ्यश्चन धातुभ्यः केवलम् उपसर्गस्य उपस्थितौ एव क इति कश्चन कृत् प्रत्ययः विधीयते, येन प्रस्थः, सुग्लः, सुम्लः इति शब्दाः सिद्ध्यन्ति। द्वितीयमुदाहरणं, प्र इति उपसर्गस्य उपस्थितौ केभ्यश्चन धातुभ्यः घञ इति प्रत्ययः विधीयते, येन प्रद्रावः, प्रस्तावः इत्यादयः शब्दाः सिद्ध्यन्ति। एतादृशानि बहूनि उदाहरणानि कृदन्तप्रकरणे वर्तन्ते। ल्यप् इति प्रत्ययः तु उपसर्गविशिष्टः एव। इत्युक्ते उपसर्गस्य योगे क्त्वा इति प्रत्ययस्य नित्यमेव ल्यप् इति आदेशः भवति। प्रपठ्य, आगत्य, नियम्य, विचिन्त्य इति अस्य कानिचन उदाहरणानि। अग्रे चतुर्थः बिन्दुः, उपसर्गस्य योगे कुत्रचित् रूपनिर्माणप्रक्रियायां कश्चन आगमः, आदेशः वा सम्भवति। यथा लभ इति धातोः य प्रत्यये कृते लभ्य इति रूपं सिद्ध्यति। परन्तु यदि लभ इति धातुः आङ् उपसर्गेण सह प्रयुज्यते, तर्हि तत्र य प्रत्ययान्तरूपम् आलम्भ्य इति भवति। अत्र उपसर्गस्य उपस्थितौ मकारस्य आगमः कृतः दृश्यते। अन्यानि अपि बहूनि उदाहरणानि सन्ति। उपसर्गस्य उपस्थितौ धातौ षत्वं नो चेत् णत्वं कृतं दृश्यते। इकारान्तस्य उकारान्तस्य उपसर्गस्य उपस्थितौ विशिष्टानां धातूनां प्रारम्भिकसकारस्य षत्वं भवति। यथा परिशुणोति, प्रतिष्ठापयति, अभिषिञ्चति इत्यादिकम्।
एवमेव रेफघटितस्य उपसर्गस्य उपस्थितौ बहूनां धातूनां प्रारम्भिकनकारस्य णत्वं भवति। यथा प्रणमति, प्रणश्यति, पराणयति, निर्णयति इत्यादिकम्। अनेन प्रकारेण उपसर्गाः धातुषु आदेशादिकं विशिष्टं परिवर्तनं कारयितुम् अपि समर्थाः सन्ति। पञ्चमः बिन्दुः, उपसर्गस्य उपस्थितौ कुत्रचित् क्रियायाः कारके अपि परिवर्तनं सम्भवति। यथा क्रुध इति धातोः प्रयोगे यस्य विषये कोपः जायते तस्य सम्प्रदानकारकं भवति इति कश्चन व्याकरणनियमः अस्ति। अतः पिता पुत्राय क्रुध्यति इति वदामः। अत्र पितुः मनसि पुत्रस्य विषये कोपः अस्ति, अतः पुत्र इत्यस्य सम्प्रदानसंज्ञा भवति, तस्याः च निर्देशाय चतुर्थी विभक्तिः प्रयुज्यते। परन्तु यदि अयमेव क्रुधधातुः उपसर्गेण सह प्रयुज्यते तर्हि यं प्रति कोपः वर्तते तस्य सम्प्रदानकारकं न अपितु तद् बाधित्वा कर्मकारकं भवति। अतः तस्य निर्देशार्थं द्वितीया विभक्तेः प्रयोगः क्रियते। यथा पिता पुत्रम् अभिक्रुध्यति। अत्र केवलम् उपसर्गः अस्ति इति कारणेन कारके परिवर्तनं कृतम् अस्ति। एवमेव रामः ग्रामे वसति, रामः ग्रामम् अनुवसति। अत्र अपि वस इति धातोः यत् अधिकरणं तस्य अनु इति उपसर्गस्य उपस्थितौ कर्मसंज्ञा भवति। एवमेव उपसर्गस्य उपस्थितौ विभक्तिपरिवर्तनम् अपि सम्भवति। यथा पितरं जानाति इत्यस्मिन् अर्थे यदि ज्ञाधातोः प्रयोगः सम उपसर्गस्य उपस्थितौ भवति तर्हि तत्र कर्मकारकस्यैव निर्देशार्थं तृतीया विभक्तिः अपि सम्भवति। यथा पित्रा संजानीते इति। एतादृशम् उपसर्गस्य उपस्थितौ विशिष्टस्य कारकस्य विशिष्टायाः विभक्तेः च विधानं सम्भवति। अग्रे गच्छामः। षष्ठः बिन्दुः, उपसर्गस्य उपस्थितौ सन्धिनियमेषु अपि परिवर्तनं जायते। यथा अकार ऋकारयोः सामान्यरूपेण गुणसन्धिः भवति, येन उभयोः अपि स्थाने अर इति विधीयते। यथा देवर्षिः। परन्तु यदि ऋकारादि धातुः अकारान्तस्य नो चेत् आकारान्तस्य उपसर्गस्य योगे विद्यते तर्हि तत्र गुणं बाधित्वा वृद्धिसन्धिः भवति। यथा प्र उपसर्गपूर्वकस्य रुच्छति इति तिङन्तस्य प्रार्च्छति इति सन्धिं कृत्वा रूपं सिद्ध्यति। अन्यदेकम् उदाहरणं ददामि। अकाराद् आकाराद् वा अनन्तरम् एकारः नो चेत् ओकारः वर्तते चेत् सामान्यरूपेण वृद्धिसन्धिः भवति। यथा एक एक एकैक, वन ओषधिः वनौषधिः इति। परन्तु अकारान्तः आकारान्तः उपसर्गः यदि एकारादेः ओकारादेः वा धातुरूपस्य योगे विधीयते तर्हि तत्र वृद्धिं बाधित्वा पररूपः एकादेशः भवति। यथा प्रधन एजते प्रेजते इति भवति, न हि प्रैजते। एवमेव प्रधन ओषति प्रोषति इति भवति। एतादृशम् उपसर्गस्य उपस्थितौ विशिष्टं सन्धिकार्यं भवितुमर्हति इति स्मर्तव्यम्। अग्रे सप्तमः बिन्दुः, समासे यदि उपसर्गः पूर्वपदरूपेण विद्यते तर्हि कुत्रचित् उत्तरपदे किञ्चित् परिवर्तनं सम्भवति। यथा प्रतिकूलाः आपः यस्मिन्। अस्मिन् अर्थे यदा बहुव्रीहिसमासः क्रियते तदा तत्र प्रति इति पूर्वपदं तथा च अप इति उत्तरपदं विद्यते। अत्र
प्रति इति उपसर्गस्य उपस्थितौ अप इति उत्तरपदस्य आदिस्थस्य अकारस्य ईकारादेशः भवति, येन प्रतीप इति शब्दः सिद्ध्यति। एवमेव संगताः आपः यत्र अस्मिन् अर्थे सम उपसर्गस्य उपस्थितौ अपि अप इति शब्दस्य अकारस्य ईकारादेशे कृते समीप इति शब्दः सिद्ध्यति। तृतीयम् एकम् उदाहरणं, प्रकृष्टे जानुनी अस्य। अस्मिन् समासे प्र इति पूर्वपदं जानु इति उत्तरपदम् इति स्थिते उत्तरपदस्य ज्ञु इति आदेशः भवति, येन प्रज्ञुः इति शब्दः सिद्ध्यति। अत्रापि एतत् परिवर्तनम् उपसर्गस्य एव सामर्थ्येन विधीयते। अन्तिमः इत्युक्ते अष्टमः बिन्दुः, कुत्रचित् यदि समासे उपसर्गः पूर्वपदरूपेण विद्यते तर्हि उपसर्गात् अनन्तरं कस्यचन विशिष्टस्य तद्धितप्रत्ययस्य विधानं सम्भवति। यथा दुर्गता शक्तिः अस्य। अस्मिन् समासे दुस्स इति पूर्वपदं तथा च शक्ति इति उत्तरपदम्। अत्र समासविधाने शक्ति इत्यस्मात् उत्तरपदात् अच इति समासान्तप्रत्ययः भवति, येन दुःशक्तः इति शब्दः सिद्ध्यति। अत्र अच इति प्रत्ययः केवलं दुस् इति उपसर्गस्य उपस्थितौ एव प्रयुक्तः अस्ति इति विशेषः। द्वितीयम् उदाहरणं, यदि कस्यचन समासस्य पूर्वपदम् उपसर्गः तथा च उत्तरपदम् अध्वन् इति शब्दः अस्ति तर्हि तस्मात् अच इति समासान्तप्रत्ययः भवति। यथा प्रगतम् अध्वानम् इति प्राध्वः। एवमेव निष्क्रान्तम् अध्वानम् इति निरध्वः। अनेन प्रकारेण उपसर्गस्य प्रभावेण केवलं धातोः अर्थे एव परिवर्तनं भवति इति न, अपितु अन्येषु बहुषु अपि स्थलेषु उपसर्गस्य प्रभावेण भिन्नानि कार्याणि सम्भवन्ति इति अत्र आशयः।